इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी LVM-3M3 इत्यस्य उपग्रहस्य सफलप्रमोचनार्थं भारतीय अंतरिक्ष अनुसन्धान संघटनाय शुभाशंसनानि प्रदत्तवान्। पर्यावरण जलवायु निरन्तरता कार्यसमूहस्य द्वितीयोपवेशनं भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं G20 सदस्य देशानां जलसंसाधन प्रबन्धन विषये श्रेष्ठकार्यप्रणालीनां प्रस्तुतीकरणेन सह अद्य समारब्धम्। इस्राइलदेशे न्यायव्यवस्थायां संशोधनानां विरुद्धं टिप्पणी कर्तुः इस्राइलदेशस्य रक्षामन्त्रिणः योआव ग्लेण्टस्य निष्कासनेन राजधान्यां विरोधप्रदर्शनानि जातानि। अपि च मुम्बई इंडियन्स दलेन 20-20 महिला प्रीमियर लीग क्रिकेट स्पर्धायाः प्रथमक्रीडाद्वन्द्वः विजितः। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी वन वेब इंडिया द्वितीय इत्यस्य अभियानस्य LVM-3M3 इत्यस्य उपग्रहस्य सफल प्रमोचनार्थं न्यू स्पेस इंडिया लिमिटेड इन स्पेस इति भारतीय राष्ट्रिय अंतरिक्ष संवर्धन प्राधिकरण केन्द्रं भारतीयान्तरिक्ष अनुसन्धान संघटन इत्येतेभ्यः शुभाशंसनानि प्रदत्तवान्। वनवेब इत्यस्य ट्वीट सन्देशस्य प्रत्युत्तरे प्रधानमन्त्री उक्तवान् यत् कार्यमिदं आत्मनिर्भरतायाः मूलभावनायां वैश्विक वाणिज्यिक प्रमोचन सेवा प्रदातारूपेण भारतस्य अग्रणी भूमिकां सुदृढं करोति। अवधेयं यत् गतदिवसे सतीश धवन अंतरिक्ष केन्द्र श्रीहरिकोटातः भारतेन LVM-3M3 इति समेत्य वन वेब इंडिया द्वितीय इत्यस्य अभियानस्य 36 उपग्रहाणि प्रमोचितानि। वन वेब इति उपग्रह संकुलः पृथिव्याः कक्षां परितः कृत्रिम उपग्रहाणां तन्त्रमस्ति, यो हि अखिलेऽपि विश्वे निर्बाधस्य अन्तर्जाल सेवा प्रदानस्य लक्ष्यं स्वीकरोति। भदेरवाह नीललोहित क्रान्ति विषयो प्रधानमन्त्रिणा मन की बात कार्यक्रमे चर्चा कृता, येन भदेरवाह कृषकाणां न केवलं आत्मविश्वासः वर्धितः, अपि च ते वैश्विक मञ्चेष् अपि प्रसिद्धिम् अधिगमिष्यन्ति। प्रगतिशील कृषकाणाम् अतिरिच्य स्थानीय निवासिनः पारम्परिक मक्का सस्योत्पादनस्य स्थाने सुगन्धित वनस्पतीनां कृषिकार्यं स्वीकृतवन्तः। एतादृशानि कार्याणि नीललोहित क्रान्तिं भारते आनेतुं सहायका भवन्ति। सः भदेरवाहस्य कृते एषः क्षणः ऐतिहासिकः इति उक्तवान्। पर्यावरण जलवायु निरन्तरता कार्यसमूहस्य द्वितीयोपवेशनं भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं G20 सदस्य देशानां जलसंसाधन प्रबन्धन विषये श्रेष्ठकार्यप्रणालीनां प्रस्तुतीकरणेन सह अद्य समारब्धम्। त्रिदिवसात्मकमिदम् उपवेशनं गुजरातस्य गान्धीनगरे महात्मा मन्दिर सम्मेलने अथ प्रदर्शनी केन्द्रे भवति। अस्मिन् उपवेशने G20 सदस्य देशानां 30-100 प्रतिनिधिभिः सह 11 आमन्त्रित देशाः 14 अन्ताराष्ट्रिय संघटनानि भागं भजन्ति। उपवेशने विषयात्मक क्षेत्रेषु यथा भूमि अपकर्ष, पारिस्थितिक संशोधने तीव्रगतिः, जैव विभिन्नतायाः समृद्धि प्रभृतिभिः विषयैः सह सतत जलवायु परिवर्तन नीललोहितार्थ व्यवस्थासु अपि विशिष्टध्यानं प्रदास्यते। भारतस्य G20 अध्यक्षतायां व्यापार निवेशश्च कार्यसमूहस्य प्रथमा संगोष्ठी श्वः मुम्बईनगरे समारप्स्यते। अस्यां त्रिदिवसात्मिकायां गोष्ठ्यां G20 सदस्य राष्ट्राणाम् आमन्त्रित राष्ट्राणाम् अन्ताराष्ट्रिय संस्थानां शताधिक प्रतिनिधयः वैश्विक व्यापार निवेशश्च सुदृढीकरणाय चर्चायां भागं भजिष्यन्ति। वाणिज्योद्योग मन्त्रालयः उक्तवान् यत् श्वः व्यापार वित्त विषये अन्ताराष्ट्रिया गोष्ठिः भविष्यति। अन्ताराष्ट्रिय गोष्ठ्याः आयोजनं भारतीय निर्यात ऋण गारंटी निगम लिमिटेड अथ च भारतस्य एक्जिम बैंक इति निर्यात आयात मुद्राकोषश्च करिष्यति। इस्राइलदेशे न्यायव्यवस्थायां संशोधनानां विरुध्य टिप्पणी कर्तुः इस्राइलदेशस्य रक्षामन्त्रिणः योआव ग्लेण्टनस्य निष्कासनेन राजधान्यां विरोधप्रदर्शनानि जातानि। गतदिवसे एकस्मिन् संक्षिप्त वक्तव्ये प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यस्य कार्यालयः समुदीरितवान् यत् प्रधानमन्त्रिणा रक्षामन्त्रिणः
कार्यभारात् मोचनं निर्णीतम्। अनेन कारणेन आराष्ट्रं जना आन्दोलिता जाता। अथ च अद्य जेरूसलम नगरे प्रधानमन्त्री बेंजामिन नेतन्याहू इत्यस्य आवासं परितः प्रदर्शनकारिण एकत्रिता सञ्जाता। रक्षामन्त्री संशोधनानां विरुध्य स्ववक्तव्यस्य विवेचनाया क्रमे सुरक्षाचिन्ता प्रस्तावितस्य अधिनियमं विरुध्य तैल अवीव नगरे जनानां प्रदर्शनम् उद्धृतवान्। नवीनविधि राजनेतृभ्य इतोऽपि अधिकं बलं प्रददाति। न्यायालयेभ्य अकुशलनेतृणां तेषां पदात् निष्कासनम् इतोऽपि दुष्करं करिष्यति। संयुक्तराज्य अमेरिकां समेत्य इस्राइलदेशस्य शीर्षसमर्थका अपि एषा व्यवस्थां प्रति आशंकिता सन्ति। संस्कृतवार्ताया संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रम आकाशवाण्या अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाष्य तन्त्रांशे अपि उपलब्धो भविष्यति। संसदः द्वयोः सदनयोः अदानी प्रकरणस्य संयुक्तसंसदीय समित्या अन्वीक्षणं कारयितुं भारतीय लोकतन्त्रोपरि राहुलगान्ध्याः टिप्पणीम् आलक्ष्य च अद्य दशमे दिवसे अपि गतिरोधः यथावत् अचलत्। प्रवर्तमाने कोलाहलमध्ये लोकसभा सायं 4 यावत् अपि राज्यसभा अपराह्ने 12 यावत् स्थगितौ जातौ। लोकसभायाम् अद्य प्रातः यदा सदनस्य उपवेशनं समारब्धं तदा कांग्रेस डीएमके दलाभ्यां सह अन्यदलानां सदस्याः मध्ये सदनम् एकत्रिताः अभवन्। अपि च अदानी प्रकरणस्य संयुक्तसंसदीय समित्या अन्वीक्षणं कारयितुं याचनां कृतवन्तः। सहैव केन्द्रीयविभागानां कथितरूपेण दुरुपयोगम् अन्यप्रकरणान् च विरुध्य निर्घोषं कृतवन्तः। कांग्रेस डीएमके अन्यविपक्षिदलानां सदस्याः निजविरोधं प्रकटयन्तः कृष्णवर्णीयानि परिधानानि अधारयन्। कोलाहलमध्ये लोकसभाध्यक्षः ओम बिरला उपवेशनस्य समारब्धादेव कतिपयक्षणानन्तरं सदनस्य कार्याचरणं सायं 4 यावत् स्थगितम् अकरोत्। राज्यसभायामपि समाना एव स्थिति आसीत्। कांग्रेस डीएमके टीएमसी बीआरएस इत्येतानि दलानि समेत्य अन्यदलानि अपि अदानी प्रकरणस्य संयुक्तसंसदीय समित्या अन्वीक्षणं कारयितुं याचनां कुर्वन्तः उच्चैर्घोषं कृतवन्तः। राष्ट्रपति द्रौपदी मुर्मू अद्य प्रातःकाले आधिकारिक्यां 2-दिवसात्मिकायां पश्चिमबंगालस्य यात्रायां कोलकातानगरे सम्प्राप्ता। पश्चिमबंगालस्य राज्यपालः डॉ सीवी आनन्दबोसः राज्य नगरनिकाय प्रकरण नगर विकासश्च मन्त्री फरहाद हाकिमः अग्निशमन राज्यमन्त्री सुजीत बासु राज्यमुख्यसचिव हरिकृष्ण द्विवेदी राज्य आरक्षि बलमहानिदेशकः मनोज मालवीयश्च राष्ट्रपतेः स्वागतं विहितवन्तः। अमेरिकायाः कैलिफोर्निया राज्यस्य सैकामेंटो काउंटी क्षेत्रे एकस्मिन् गुरुद्वारस्थात् बहिः जातायां गोलिकाप्रहारस्य घटनायां 2 जनौ व्रणितौ। मुम्बई इंडियन्स दलेन 20-20 महिला प्रीमियर लीग क्रिकेट स्पर्धायाः प्रथमक्रीडाद्वन्द्वः विजितः। तेन ह्यः सायं मुम्बय्याः ब्रेबोर्न स्टेडियम इत्यस्मिन् क्रीडाङ्गणे दिल्ली कैपिटल्स दलं 7 क्रीडकानां हानौ पराजितम्। मुम्बई इंडियन्स दलाय विजयमधिगन्तुं 32-100 धावनाङ्कानाम् आवश्यकता आसीत्। यान् विरुध्य तेन 19 कन्दुकक्षेपचक्रे क्रीडकत्रयाणां हानौ 34 धावनाङ्काः समर्ज्य क्रीडायां विजयः अधिगतः। ग्रामीण विकास मन्त्रालयः श्वः 19 कैप्टिव नियोक्तृभिः सह एमओयू इत्यस्मिन् सन्धिपत्रे हस्ताक्षरं करिष्यति। तथा अपि च तेभ्यः दीनदयाल उपाध्याय ग्रामीण कौशल योजनायाः अन्तर्गतं 31,000-अधिकेभ्यः ग्रामीण दरिद्र युवकेभ्यः प्रशिक्षणं आजीविकासाधनं च प्रदातुं लक्ष्यं प्रदास्यति। ते न्यूनातिन्यूनं 6 मासपर्यन्तं प्रतिमासं न्यूनतम 10,000 रूप्यकाणां वेतनेन सह आजीविकां प्रदास्यन्ति। दीनदयाल उपाध्याय ग्रामीण कौशल योजनायाः मूल्योद्देश्यं ग्रामीण युवकेभ्यः स्थायिरूपेण लाभदायक स्थानप्रदानमस्ति। श्वः नवदिल्ल्यां ग्रामीण विकास अथ पंचायती राजमन्त्री गिरिराजसिंहस्य च उपस्थितौ अस्मिन् ज्ञापनपत्रे हस्ताक्षरं भविष्यति। अस्मिन् अवसरे सिंहमहोदय केचिद्भ्यः अभ्यर्थिभ्यः अपि नियुक्तिपत्राणि वितरिष्यति। येषां योजनायाः अन्तर्गतं समानं प्रशिक्षणं जातम् आसीत् इति वार्ताः।